ॐ हिरण्यवर्णाचुचयः पावकाया सुजातः कश्यपो यास्मिन्त्रः अग्निया गर्भन्ततिरे विरूपास्तान आवश्यष्ट्यो न भवन्तु यासाहुं राजा वरुणो यादिमध्ये सत्यानृते अपपश्यञ्जनानाम् मधुश्चुदश्चुषयो याः पावकास्तान आवश्यष्ट्यो न भवन्तु यासां देवादिवि गृह्णन्ति भक्षण्या अन्तरिक्षे बहुता भवन्ति या पृथिवीं वयसो नतन्ति शुक्रास्तान आवश्यष्ट्यो न भवन्तु शिवेन मा चक्षुषा पश्यतावशिवया तनुवो बस्मृततत्वचं मे सर्वाकुम् अग्निहुं रक्षुषदो हुवे वो मयि वर्चो बलमोजो निदत्त पवमानः सुवर्जनः पवित्रेण विशर्षणीः यः पोदा स पुनन्दु मा देवजनाः पुनन्दु मनवोदियाः पुनन्दु विश्व आयवः जातवेदः पवित्रवद् पवित्रेण पुनायिमा शुक्रेण देवदीत्यद् अग्ने क्रत्वा क्रतूं रणो यत्ते पवित्रमर्षिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसविदः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्याकात् यस्यै बह्वीस्तनुवो वेदभृष्टाः तया मतन्तः सदमाद्येषु वयकृष्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वादः प्राणेने शिरो मयोभूः द्यावा पृथिवी वयसा वयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सविदस्तृभिः वर्चिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कसः तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरत्येति ऋषिभित्संवृतहुं रसं सर्वहुंसभूतमश्नाति स्वदिदं मातरिष्वना पावमानीर्यो अत्येति ऋषिभित्संवृतहुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्विर्मतोदकं पावमानी स्वस्य यनी सुदुका हि भयस्वती ऋषिभित्संवृतो रसः ब्राह्मणेष्वमृतहुं हितं पावमानीर्तिसन्तुणः इमं लोकमतो अमुं कामान् समर्पयन्तु नः देवीर्देवैः समावृताः पावमानी स्वस्य यनी सुतुका हि कृतच्युतः ऋषिभित्संवृतो रसः ब्राह्मणेष्वमृतहुं हितं येन देवा पवित्रेण आत्मानं पुनते सता तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सदोद्यामहुं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनादु सोमस्वस्त्या वरुणशमीष्ट्या यमो राजा प्रवृणाभिः पुनादु मा जातवेदा मोर्जयन्त्या पुनादु ॐ भूर्भुवस्सुवः तच्चयोरावृणीमहे कादुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे शं चतुष्पदे ॐ
त्र्यम्बकाय विद्महे पासहस्ताय धीमहि तन्नो वरुणः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।